ग्लो ऐ नमो भगवती वार्ताली वार्ताली वाराही वाराही वरः मुखि वरः अन्धे अन्दिनि नमः रुन्दिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षोर्मुखगतिजुवा स्तम्भनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु ऐं क्लौं ठः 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 ॐ आश्राय पट् स्वाहा ऐं ग्लौं ऐं नमो भगवती वार्ताली वार्ताली वाराहि वाराहि वरःमुखि वरहामुखि अन्धे अन्दिनि नमः उन्धेरुन्दिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगतिरूपा स्तम्भनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु ऐं क्लौं ठः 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 ॐ आश्राय पट्वाहा ऐं ग्लौं ऐं नमो भगवती वार्ताली वार्ताली वाराही वाराही वरः मुखि वरः अन्धे अन्दिनि नमः वृन्धेरुन्दिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षोर्मुखगतिजुवा स्तम्भनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु ऐं क्लौं ठः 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 ॐ आश्राय पट् स्वाहा ऐं ग्लौं ऐं नमो भगवती वार्तालिवार्तालि वाराहि वाराहि वरहामुखि वरहामुखि अन्धे अन्दिनि नमः रुन्दिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुः खगगतिरूपा स्तम्भनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु ऐं क्लौं ठः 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 आश्राय पट्वाहा ऐं ग्लौं ऐं नमो भगवती वार्ताली वार्ताली वाराहि वाराहि वरहामुखि वरहामुखि अन्धे अन्दिनि नमः उन्धेरुन्दिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षोर्मुखगतिचूहा स्तम्भनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु ऐं क्लौं ठः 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 ॐ आश्राय पट् स्वाहा ऐं ग्लौं ऐं नमो भगवती वार्ताली वार्ताली वाराहि वाराहि वरःमुखि वरहामुखि अन्धे अन्दिनि नमः रुन्दिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षुर्मुखगतिजुहा स्तम्भनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु ऐं ग्लौं ठः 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 ॐ आश्राय पट्वाहा ऐं ग्लौं ऐं ॐ भगवती वार्तालि वार्ताली वाराहि वाराहि वरहामुखि वरहामुखि अन्धे अन्दिनि नमः वन्धेरुन्दिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्व वाक्सिद्धचक्षुर्मुखगतिरूपा स्तम्भनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु ऐं क्लौं ठः टः ठः ठः ॐ आश्राय पट्वाहा ऐं ग्लौं ऐं नमो भगवती वार्ताली वार्ताली वाराहि वाराहि वरः मुखि वरः मुखि अन्धे अन्धिनि नमः वन्धेरुन्दिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षोर्मुखगतिचुह्वा स्तम्भनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु ऐं क्लौं ठः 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 ॐ आश्राय पट् स्वाहा ऐं ग्लौं ऐं नमो भगवती वार्ताली वार्ताली वाराहि वाराहि वरः मुखि वरहामुखि अन्धे अन्दिनि नमः वन्धेरुन्दिनि नमः जम्भे जम्भिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्ववाक्सिद्धचक्षोर्मुखगतिजू स्तम्भनं कुरु कुरु शीघ्रं वश्यं कुरु कुरु आङ्ग्लां ठः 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 ॐ आश्राय पट्वाहा